गणेशाय नमः। श्री सरस्वती देव्यै नमः। श्री मंगलमूर्तये नमः। ओम इष्ट देवताभ्यो नमः। ओम कुल देवताभ्यो नमः। ग्राम देवताभ्यो नमः। स्थानीय देवताभ्यो नमः। वास्तु देवताभ्यो नमः। वाणी हिरण्यगर्भाभ्यां नमः। सची पुरंदराभ्यां नमः। उमा महेश्वराभ्यां नमः। ओम लक्ष्मी नारायणाभ्यां नमः। ओम सर्वाभ्यः देवीभ्यः सर्वेभ्यो देवेभ्यो नमः। यत्र स्थापित पुराण पुरुषोत्तम स्थापित पूजा पुराण पुराण पुरुषोत्तमाय नमः। पुरुषोत्तमाय नमः। नमो भगवते वासुदेवाय। क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमः। स्वाहा। सचिद आनंद रूपाय विश्वोत्पत्त्यादि तवे तपत्रय विनाशाय श्रीकृष्णाय वयं नमः। ॐ सुमुख सचैकदन्तश्च कपिलो गजकर्णकः लंबोदरस्य विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि त्रिसन्ध्याय पठे नरः। जीवाग्रे वसते तस्या ब्रह्मरूपा सरस्वती। श्री सरस्वती माता जयतु। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या भाषय स्मरे नित्यं आयु कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशीं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्याय पठे नर। न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं भक्तियुक्तेन चेतसा संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। यो चाहिँ तिमीहरूले सधैँ सुन्नु है, पढ्न आउँछ।